वासरः वासरस्तु स्थिरवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेष विशिष्टायां सुविधौ इदानीम् अनाद्य विद्यावासरय संचारचित्रेऽस्मिन् महदिनानायोनिषु जलित्वा केनापि भाग्यविशेषेण मम जन्माभ्यासादि जन्मप्रभृति एतत् क्षणपर्यन्तं मनोपाक्काय कर्मभिः ज्ञानतः अज्ञानतः कृतानां पापानां महापातक उपपातकादि नवविधानां पापानाम् अवनोरद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं गङ्गामार्गाभिः सप्तर्षिमण्डलपर्यन्तं कृतराशेः वर्षसहस्रावसाने एकैक बालुकापकर्षक्रमेण सर्वराष्ट्रपकर्षसंमितकाले शाश्वत शिवलोके नित्यनिवासनिध्यर्थं तिलैः सूर्यमण्डलपर्यन्तं रवैः चन्द्रमण्डलपर्यन्तं पाशैः ध्रुवमण्डलपर्यन्तम् इत्यादिना पठात् मम दशपूर्वेषां दशावरेषां मम वंशानां मया सह मत्वंशानां सर्वेषां पितॄणां नरकादुत्तीर्या शाश्वत शिवलोकवाप्त्यर्थं त्रिगुणीकृता अग्निस्तोमा अतिरात्रा आत्तोर्यावा सान्तपदा बालपेया पौण्डरीका अश्वमेधाली सम्पूर्णा सकलफलावाप्त्यर्थं शैवोक्तप्रकारेण सालङ्कृता सहिरण्योदका कन्यादानमहङ्करिष्ये कन्याङ्करकसम्पन्नाङ्करकाभरणैरिकां दास्यामि शम्भवे तुभ्यं ब्रह्मलोकजिगीषया कन्ये मागतो भूयाः कन्ये मे देहि पार्श्वयोः कन्ये मे सर्वतो भूयाः भक्तानात् मोक्षमाप्नुयाम् विश्वम्भरः पञ्चभूताः साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि पितॄणां तारणाय वै श्रीलक्ष्मीनारायण ध्यान सावधान
ಕಮನೀಯ ಕೋಮಲ ಕರೈ ಆದ್ರಾಕ್ಷ.